श्रीमद्भागवत् द्वादशस्कन्धः अथ तृतीयोऽध्यायः श्रीशुक उवाच दृष्ट्वात्मनि जये व्यग्रान् नृपान् हसति भूरियम् अहोमा विजिगीषन्ति मृत्युः क्रीडनकान् नृपः काम एष नरेन्द्राणां मोघः स्याद्विदुषामपि येन येति पूर्वं निर्जित्य षड्वर्गं जेष्यामो राजमन्त्रिणः ततः सचिवपौराप्त करीन्द्रानस्य कण्टकान् एवं क्रमेण जेष्यामः पृथ्वीं सागरमेखलाम् इत्याशाबद्धहृदया न पश्यन्त्यन्तिकेन्तकम् समुद्रावरणां जित्वा मां विशन्त्यब्धिमोजसा कियदात्मजयस्यैतन्मुक्तिरात्मजये फलम् या विसृज्य मनवस्तुताश्च गता गतागत युद्धे तं मं जेश्यन्तबुद्धय मत्ते पितृपुत्राण भ्रातृण चाग्रह चाते हसताज्ये ममताबेता ममी कृत्सना मूढ़ेति वादिन स्पर्धम घ्नती म्रीय मत्ते पृथुः पुरूरवागाधिर्नहुशो भरतोऽर्जुनः मान्धातासगरो रामः खट्वाङ्गो धुन्धुहारघुः तृणबिन्दुर्ययातिश्च शर्यातिश्शन्तनुर्गयः भगीरथः कुवलयाश्वः ककुत्स्थो नैषधो नृगः हिरण्यकशिपुर्वृत्रो रावणो लोकरावणः नमुचिः शम्बरो भौमो हिरण्याक्षोथ तारकः अन्ये च बहवो दैत्या राजानो ये महेश्वरः सर्वे सर्विद शूर सर्वे सर्वजित जिता ममता कृत्वो वर्तंत कृत्चर्मर्त्यधर्मिण कथावशेषा कालेन कृता कृताविभो कथा इमास्ते कथिता महीयसा विताय लोकेशु यश परेयुषा विज्ञान वैराग्य विवक्षया विभो वचो विभूतिर्न तो पारमार्थ्यम यस्तुत्तम श्लोक गुणानुवाद संगीयते भीक्षण मंगलघ्न तमेव नित्यं शृणुयाद भीक्षण कृष्णे मलां भक्तिम भीप्समान राजो वाच केनोपायेन भगवन् कलिर्दोषान् कलौ जनः विधमिष्यन्त्युपचितांस्तन्मे ब्रूहि यथा मुने युगानि युगधर्मांश्च मानं प्रलयकल्पयोः कालस्येश्वररूपस्य गतिं विष्णुर्महात्मनः हा। श्रीशुक उवाच कृते प्रवर्तते धर्मश्चतुष्पात्तज्जनैर्धृतः सत्यन्दया तपोदानमिति पादा विभो संतुष्ट करुणात्र शांता दांतास्तिशव आत्म सदृश प्रायश्रमण जनताया धर्मपदान तुशो हीयते शनै अधर्मपैरनृत हिंसा सतोष विग्रह तदा क्रिया तपोनिष्ठा नासानपटात्रिकास्त्रृद्धा वर्णा ब्रह्मोतरा नृप तपस्त्यदया रसति द्वापरे हिंसा तोष्ट्यनृतर्मलक्षण यशस्वो महाशाला स्वाध्याध्ययन रढ़कुटुबिनो हृष्टा वर्ण क्षत्रजोर कलौ तो धर्महतूनाशो धर्मेतु एधमान क्षीय ह्यंते सोपक्ष्यति तस्लुब्धा दुराचारा निर्दया शुष्कवै दुर्भगा भूरतर्षाच शूद्रदोत्तराज रजस्तमती दृश्य गुणा कालसंचोदितास्ते वै पिरीवर्तंता आत्म प्रभव सत् मनोबुद्धींद्रििया च तदा कृतयुगं विद्याज्ज्ञाने तपसि यदरुचिः यदा धर्मार्थकामेषु भक्तिर्भवति देहिनां तदा त्रेतारजो वृत्तिरिति जानीहि बुद्धिमन् यदा लोभस्त्वसन्तोषो मानो दम्भोऽथमत्सरः कर्मणाञ्चापि काम्यानां द्वापरं तद्रजस्तमः यदा मायानृतं तन्द्रा निद्रा हिंसा विषादनं शोको मोहो भयं दैन्यं सकलिस्तामसस्मृतः यस्मात् क्षुद्रदृशो मर्त्यः क्षुद्रभाग्या महाशनः कामिनो वित्तहीनाश्च स्वैरिण्यश्च स्त्रियो सतिः दस्युत्कृष्टा जनपदा वेदाः पाखण्डदूषितः राजानश्च प्रजाभक्षः शिश्णो दरपरा द्विजः अव्रतावटवोशौचाभिक्षवश्च कुटुम्बिनः तपस्विनो ग्रामवासा न्यासिनोत्यर्थलो रुस्वकाया महाहारा भूर्यपत्यागत हर्यः शश्वत्कटुकभाषिण्यश्चौर्यमायोरुसाहसाः पणयिष्यन्ति वै क्षुद्राः किराटाः कूटकारिणः अनापद्यपि मंस्यन्ते वार्तां साधुजुगुप्सितां पतिं त्यक्ष्यन्ति निर्द्रव्यं भृत्या अप्यखिलोत्तमम् भृत्यं विपन्नं पतयः कौलङ्गाश्चापयस्विनिः पितृभ्रातृसुहज्ज्ञातीन् हित्वा सौरतसौहृदः ननान्दृश्यालसंवादादीनास्त्रैणाः कलौ नरः शूद्राः प्रतिग्रहीष्यन्ति तपो वेषोपजीविनः धर्मं वक्ष्यन्त्यधर्मज्ञा अधिरुह्योत्तमासनम् नित्यमुद्विग्नमनसो दुर्भिक्षकरकर्षितः निरन्ने भूतले राजन्ननावृष्टिभयातुरः वासोन्नपानशयनव्यवायस्नानभूषणैः हीनाः ही पिशा भविष्यन्ति कलौ प्रजाः कलौ काकिणिकेऽप्यर्थे विगृह्य त्यक्तसौह्रदः त्यक्ष्यन्ति च प्रियान् प्राणान् हनिष्यन्ति स्वकानपि न रक्षिष्यन्ति मनुजाः स्थविरौ पितरावपि पुत्रान् सर्वार्थकुशलान् क्षुद्राः शिष्णोदरं भरः कलौ न राजन् जगतां परं गुरुं त्रिलोकनाथानौत्तपादपङ्कजम् प्रायेण मर्त्या भगवन्तमच्युतं यक्ष्यन्ति पाखण्डविभिन्नचेतसः यन्नामधेयं म्रियमाण आतुरः पतनस्खलन वा विवशो गृणन पुमा विमुक्तर्मागल उत्तम हरति यक्ष्य तंग जन पुंसा कलीषांद्रव्यदेशमसंभवान्वान्तस्थो भगवान्षोत्तम श्रुत संकर्तिध्या तो पूजिताद्रुतवा तो नृणुति भगवान््रृत्स्थो जन्मुताशुभ यथा हेम्नि स्थितो वह्निर्दुर्वर्णं हन्ति धातुजम् एवमात्मगतो विष्णुर्योगिनामशुभाशयं विद्या तपःप्राणनिरोधमैत्रीतीर्थाभिषेकव्रतदानजप्यैः नात्यन्तशुद्धिं लभतैन्तरात्मा यथा हृदिस्थे भगवत्यनन्ते तस्मात्सर्वात्मनाराजन् हृदिस्थं कुरु केशवम् म्रियमाणोंवस्त यासी परा गति म्रियमाणरभिध्येयो भगवान्म्भ न्यंग सर्वात्माश्रय कलेदोष निधे राजजन्स््येको महान्गुण कीर्तना परम मुक्तसंग्रजे कृते यध्याय विष्णु त्रेतायां यजतो मुख्य द्वापरे परिचर्यायाम कलौ त्धरी इति श्रीमद्भागवते महापुराणे पारमहस्यां संहितायां द्वादशस्कंधे तृतीय ध्याय श्रीकृष्णार्पणमस्तु